श्रीभगवानुवाच इमं विवशते युगं प्रोक्तवानहम् अव्ययं विवशान्मनो प्राहु मनुरीक्षो वाकवे अब्रवीत् एवं परंपरा प्राप्तमेमं राजसाय विदुः सकाले नेहो महता उगो नष्टः परंताप वायं महते यद्युगः प्रक्तः पुरातनः भक्तयोषिमेषक च इति रहस्यं हि एतत्तुत्यमम् अर्जुन उवाच अपरं भवत जन्म परं जन्म विभास्यतः कथम एतद्विजानीयं तमदौ प्रकृतवानिति श्रीभगवानुवाच बहुनि मे व्यतीतानि जन्मानि तव च अर्जुन तानि अहं वेद सर्वाणि न त्वां वेद परन्तप अजयोऽपि सन्नासो वायो आत्मा भूतानामीश्वरोऽपि शानो प्रकृतिं समुद्दिष्ट्या सम्भवामि आत्ममायया यदा यदा हि धर्मस्य ग्लानिर् भवति भारत भूत्यानामधर्मस्य तदात्मानं सृजामि अहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यमेवं यो वेत्ति तत्यतः त्यक्तो वा देहं पुनर्जन्म नैति मामेति स अर्जुन वितरागो भय क्रोध मन्माया मामोपश्रितः बहुवो ज्ञान तपस्या पूत मद्भावमागतः ये अथा मां प्रपद्यन्ते तं तथा एव भजामि अहं मम अनुवर्तानि वर्तन्ते मनुष्याः पार्थ सर्वशः कांक्षन्तः कर्मणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मानुषे लोके सिद्धि भवति कर्मजा चतुर्वर्ण्यं मया सृष्टिं गुणकर्म विभागस्य तस्य कर्तारमपि मां विद्धा कर्तारम् अव्ययम् न मां कर्माणि लिप्स्यन्ति न मे कर्मफले स्पृहा इति मां यो अभिजानाति कर्मभिन्स्य बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वयोऽपि मुमुक्षुभिः कुरु कर्म एव तस्मात् तं पूर्वैः पूर्वतरं कृतं किं कर्म इति कवयोऽपि अत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञो ज्ञात्वा मोक्ष्यसे अशुभात् कर्मण्यपि बद्धावां च विकर्मणः अकर्मण्यश्च बद्धावां गहना कर्मण गतिः कर्मण्य कर्म यः पश्चात् अकर्मण्य च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्ण कर्म कृत् यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्ध कर्माणां तमाहु पंडितं बुधाः त्यक्त्वा कर्म फल संगम नित्योत्थितो निराश्रयः कर्मण्येव प्रवृत्तोऽपि न एव किंचित् करोति स निराशीर्यत्यात्मा त्यक्त सर्वपरिगृह्य शारीरं केवलं कर्म कुर्वन्नाप्नोति किलीविषं यदृश्यात् लाभ सन्तुष्ट्यो दन्दातीत विमर्शिरः समूह सिद्धाव सिद्धौ च कृतायोपि न निवर्धते गतो संज्ञस्य ज्ञानयवस्थित चेतसः यज्ञाचारोतः कर्म समग्रं कुरु विलीयते ब्रह्मणार्पणं ब्रह्मणयो ब्रह्मणाग्न ब्रह्मण हुतं ब्रह्मण एव तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवमेव परे यज्ञं यज्ञेन पर्यपासते ब्रह्मज्ञ वय परे यज्ञं यज्ञेन एव उपजुहुति श्रोतादीनीन्द्रियाणि योन्ये संयम अग्निषु जुहुति शब्दादीन् विषयान्योन्ये इन्द्रियान् अग्निषु जुहुति सर्व इंद्रिय कर्माणि प्राण कर्माणि च परे आत्मसंयम यज्ञौ जुहुति ज्ञान दीपिते द्रव्य यज्ञस्तप यज्ञ योग यज्ञस्तथा परे श्रद्धा ज्ञान यज्ञ यतः संशित व्रता अपाने जुहुति प्राणं प्राणे अपानं तथा परे प्राणापान गतिरुद्धा प्राणायाम परायण अपरे नियता आहारः प्राणां प्राणिनोषु जुहीति सर्वेऽपि अत्रे यज्ञविद यज्ञस्वपित कल्मषः यज्ञशिष्टामृत भुज यान्ति ब्रह्म सनातनं नायं लोकोऽस्ति यज्ञस्य कुतयोऽन्नः कुतो सत्यम् एवं बहुविद्या यज्ञाः विविधता ब्रह्मण मुखे कर्मजां विद्येतान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञान यज्ञः परन्तप सर्वं कर्म कीलं पार्थ ज्ञाने परिसमापते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवाया उपदेक्षन्ति ज्ञानं ज्ञानिनः तत्त्वदर्शिनः
यज्ञो ज्ञात्वा न पुनमोहमेवं यशस्वी पाण्डवभयेन भूतानि अशेषानि द्रक्ष्यात्मनि अथो मयि चेदोस् पापेभ्यः सर्वेभ्यः पापोकृतामः सर्वं ज्ञानाप्लवनैव वृजीनां सन्तरिष्यसि यतैधंसि समाधिर्वग्निर्भस्मासात् कुरुते अर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तस्यमुग संसिद्धः कालेनात्मनि विन्दति श्रद्धा लभते ज्ञानं तत्परः सं यतो इन्द्रियः ज्ञानं लब्धा परं शान्तिम् अचिरेणाधिगच्छति अज्ञश्रद्धाधानश्च संशयात्म विनश्यति नायं लोकोऽस्ति न परो न शोकं संशयात्मनः यागसंन्यस्तकर्माणां ज्ञानसंसेन संशयमात्मवन्तं न कर्माणि निबद्धन्ति धनञ्जय तस्मात् ज्ञानसमभूतं रीतिस्यां ज्ञानसेन आत्मनः चित्तेनैनं संशयमोघम् आतिष्ठ उत्तिष्ठ भारत हरे कृष्ण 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 हरे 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 राम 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 हरे हरे इति श्रीमद्भागवत गीतार चतुर्थाध्याये रथज्ञान योगेर श्लोक पाठन संपूर्णम हरे कृष्ण।